नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुप्रचोदयात् दशकं नाल्पद् पूदनामोक्षं तदनुनन्दममन्दशुभास्पदं नृपुरीं करदानकृते गदं समवलोक्य जकादभवत्पिता विदितकं सहाय जनोद्यमा ऐ सखे तव बालगजन्म मा निजात्मजन्मवत् इति भवत्पितृताम्रजनायके समधिरूप्यशंसतमादरात् इह च सन्ध्यनिमित्तशतानि ते कडगसीम्नि ततो इति च तद्वचसाव्रजनायको भवतपाय भिया द्रुतमाययौ अवसरे खलु तत्र च काचन व्रजपते मधुराकृतिरङ्गना तरलषट्पदलाकुन्द कपटपोदगते निकटं गदा सपदि साहृतबालकचेतना निशिचरान्वयजा किलपूदना व्रजवधूष् केयमिधि क्षणम् विमृशतिषु भवन्तमुपाददे ललितभावविलासहृदात्मभिर् युवतिभि प्रतिरोधुमपारिता स्तनमसौ भवनान्दनिषेदुषी प्रददुषी भवते कबडात्मने समधिरुह्य तदङ्गमशङ्गितस्त्वमध बालकलोपनरोषित महदिवाम्रफलं कुशमण्डलं प्रदिचुचूषिध दुर्विषदूषितम् असुभिरेव समं धयदि त्वयि स्तनमसौ स्तनितोपमनिस्वना निजं वपु प्रदिकदा प्रविसाद्य प्रविसार्य भोजा उभौ